कार्तिक नाम देवस्य, यशस्विनी नाम देवस्य, दुष्यंत कुमार नाम देवस्य, गौरिका नाम देवस्य, रामादेव नाम देवस्य, सर्वरूपाणां अभिराम देवस्य, भानु नाम देवस्य, लता नाम देवस्य, सर्वरूपाणां समानवानां क्षेमः सर्वलोकस्य नाम देवस्य, सीताराम देवस्य, कल्याण नाम देवस्य, మా అమ్మవారి దగ్గర పుష్పం చేతికి తీసుకోండి. అయం పృథ్వీతత్వాత్మికాయే లలితా త్రిపుర సుందర్యై గంధం పరికల్పయామి ఆకాశత్వాత్మికాయై పుష్పం పరికల్పయామి వాయుస్తత్వాత్మికాయై ధూపం పరికల్పయామి బ్రహ్మతత్వాత్మికాయై దీపం పరికల్పయామి అమృతత్వాత్మికాయై అమృతోపహార నైవేద్యం పరికల్పయామి సప్తర్వతత్వాత్మికాయై తాంబూలాది సర్వోపచారాన్ పరికల్పయామి నమః. పుష్పం నమస్కారం చేసుకుని అమ్మవారి దగ్గర పెట్టండి. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. అందరూ కూడా యొక్క పుష్పంతో అర్చన చేస్తూ ఉండండి. ఓం శ్రీమాతా శ్రీ మహారాజ్ఞి శ్రీమత్సింహాసనేశ్వరి చిదగ్నిగుండ సంభూతా దేవకార్య సముద్యత ఉద్యద్భానుసహస్రాభా త్రిగర్భాహు సమన్విత రాగస్వరూప పాశాఢ్య క్రోధాకార అంకుశోజ్వల మనోరూపేక్ష కోదండా పంచతన్మాత్రసాయక నిజారుణ ప్రభా పూరామంచ బ్రహ్మాండ మండల చంపకాశోక పున్నాక సౌగంధి కలసత్కజ పురవిందమణిశ్రేణీ కనకోటి రమండిత అష్టమీ చంద్ర విభ్రాజ దళితరశోభిత ముఖచంద్రకలంకాపా మృగనాభి విశేషిక వదన స్మర మాంగళ్య గృహతోరణ చిల్లిక వర్తలక్ష్మీ పరివాహాచలం మే నాభలోచన నవచంపక పుష్పాభా నాసా దండ విరాజిత తారాకాంతి తిరస్కారీ నాసాభరణమాసుర కదంబమంజరి కృతా కర్ణపూరా మనోహర తాటంకైకలీభూత తపన ముఖమండల పద్మరాగసిరాదర్శ పరిభావి కపోలభూః నవవిద్రమ బింబశ్రీనిత్తారి రతనచ్చద శుద్ధ విద్యాంకురాకార ద్విజ పంక్తిద్వయోజ్వల कर्पूरवीटिकामोद समाकर्षदिगन्तर निज सल्लाप माधुर्या विनर्भक्षितकक्ष्यपि मन्दस्मितप्रभा पूरामच्युत्कामेश मानस अनाकलित सादृश्या जपुकश्रीविराजिता। कामेशबद्धमङ्गल्या सूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकालोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिवनस्तनि नाभ्यालवालरोमालीलता वलकुचद्वयी लक्षरोमलतादारा तासमुन्नेयमध्यमा स्तनभारतलन्मध्यपट्टवन्दवलित्रया अरुणारुणकौस्तुम्बा वस्त्रभास्वद्गटीगटी रत्निकिङ्किनि कारम्यारसना कामेशज्ञात सौभाग्यामार्तवोरद्वयान्विता माणिक्यमुकुटाकारा जानुद्वय विराजिता इन्द्रगोपपरिक्षिप्ता स्मरतूनाभुजङ्गिका गूढगुल्पाकूर्मपुष्टाजेष्णुप्रपदान्विता नखधितिथि सञ्चन्न नमज्जनतमोगुणा प्रदद्वयप्रभाजाला पराकृतसरोरुहा शिञ्जानवनिमञ्जीरमण्डितश्रीपदाम्बुजा वरालेमन्दगमनमहालावण्यशेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्गस्था शिवा स्वाधीनवल्लभा सुमेरशृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्थकदम्ब वनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी देवर्षगण संगात स्तूयमानात्मवैभव भण्डास्रवदोद्युक्ता शक्तिसेना समन्विता संपत्करी समारूढा सिन्दुरव्रजसेविता अश्वारूढाधिष्ठिताश्वा कोटिकोटिभिरावृता चक्रराजरथारूढा सर्वायुधपरिष्कृता जयचक्ररथारूढा मन्त्रिणी परिसेविता गिरिचक्ररथारूढा दण्डनादा पुरस्कृता ज्वालामालिनिका क्षुप्ता वह्निप्राकारमध्यगा भण्डसैन्योधोद्युक्ता शक्तिविक्रमहर्षिता नित्या पराक्रमाटोपा निरीक्षण समुत्सगा भण्डपुत्रवदोद्युक्ता बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचित विशङ्गवदतोषिता विशुक्रप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोक कल्पित श्रीगणेश्वर महागणेश निर्भिन्न विघ्न यंत्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्य वर्षिणि कराङ्गोलनकोत्पन्न नारायण दशाकृते महापाशुपतास्त्राग्नेन दग्धासुरसैनिका कामेश्वरास्तनिर्दग्ध सबन्धासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभव हरनेत्राग्न संदग्ध काम संजीवनौषधिः श्रीमद्भागवगूढैकस्वरूपमुखपङ्कज कण्ठादष्कटिपर्यन्त मध्यगूढस्वरूपिणि शक्तिगूढैकनापण्यकच्यतो भागधारिणि मूलमन्त्रात्मिका मूलकूटत्रयकलेबरा कुलामृतैकरसिकाकुलसङ्केतपालिनि कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्थ समयाचारतर्पला मूलाधारैकनिलया ब्रह्म ग्रन्थि विभेदिनि मणिपूरान्तरजिता विष्णु ग्रन्थि विभेदिनि आज्ञाचक्रान्तरालस्था रुद्र ग्रन्थि विभेदिनि सहस्राराम्बुजारूढा सुधाचाराभिवर्षिणि कटिलता समर्चिश्चक्रो परिसंस्थिता महाशक्तिकण्डलनी विशदं ददनीयसि भवानी भावनागम्या भवारण्याकुटारिका भद्रप्रिया भक्तिर्भक्तिसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्याभयावः शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिबानना शादोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुरा निर्गुणा निष्कला शान्ता निष्कामा निर्वप्लवा नित्यभूता निर्विकारा निष्पवञ्जा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निर्वार्यनिरीश्वरा नीरागारा गमदना निर्मदा मदनाशिनी निश्चन्दा निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता अन्द्रे निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया निर्विकल्पा निराबाधा निर्भेदा निर्धनाशिनी निर्नाशा मृत्युमदनी निष्प्रिया निष्परिग्रह निस्तुला नीलचतुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुर्गा हन्ते सुखप्रदा दुष्टदूरा दुराचारा शमनी दोषवर्जिता सर्वज्ञना सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वमंगला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमंत्रस्वरूपिणी सर्वयंत्रात्मिका सर्वतंत्ररूपमनोन्मणि माहेश्वरी महादेवी महालक्ष्मणप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारथिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी महातंत्रा महामंत्रा महायंत्रा महासना महायागक्रमाराध्या महावीरवभूषिता माहेश्वर महाकल्प महाताण्डवदाक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्टुपचाराध्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता विद्या चंद्र विद्या चंद्र मंडल मध्यगा चारुरूपा चारुहासा चारु चंद्रकलाधरा चराचर जगन्नाथा चक्र राजा निकेतना पार्वती पद्मनयना पद्मराग समप्रभा पंचप्रेतसनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंद विज्ञान गणरूपिणी ध्यानध्येय रूपा धर्मा धर्मवर्जिता विश्वरूपा जागरणी सुगन्धि तैजसात्मिका शुद्धा प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्थावर्जिता सृष्टिकर्त्रे ब्रह्मरूपा गोत्रे गोविन्दरूपिणी संहारिणी रुद्ररूपतिरोधानकरीश्वरी सदाशिवानुग्रहदा पञ्चकृत्यपरागिना भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेषनिमिषोत्पन्नविपन्न भुवनावलिः सहस्रशीर्षवदना सहस्राक्षि सहस्रपाद आब्रह्मगीतजननी वर्णाश्रमविदागिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा श्रुतिश्रीमन्दसिन्दूरीकृतपादाब्जधूलिका सकलागमसन्दोहसिद्धिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादनितना हरिब्रह्मेन्द्रसेविता नारायणी नादरूपनादरूपनामरूपविवक्षिता श्रीकारी श्रीमती हृद्याहियोपाधेयवक्षिता राजराजार्जिता राज्ञे रम्या राजीवलोचना रञ्जनी रमणी रस्यारण्यकिङ्किणेकला रमा रागेन्द्रवदनारतिरूपार्तिप्रिया रक्षाकरी राक्षसिज्ञे रामा रमलम्बटा काम्या कामकला रूपागतं वकुसुमप्रिया कल्याणी जगता गन्धकरुणारससागरा कलावती कलालापा कान्ता कादम्बरिप्रिया वरदा वामनयना वारुणी मदविप्पला विश्वादिका वेदवेद्यारण्या चलनिवासिनी विधात्री वेदजननी विष्णुमायाविलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृत्तिर्मुक्ता क्षेत्रपाला समर्चिता विजया विमला वन्द्या वन्दारजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पितपशुपाशविमोचिनी संहृदाशेषपाचान्ता सदाचारप्रवृत्तिका तापत्रयाग्निसन्तप्तसमाह्लादनचन्द्रिका तरुणी तापसाराध्यातनमध्यातमापः चितस्तत्पदलक्ष्यासादिदेकरसरूपिणी स्वात्मानन्दलविभूता ब्रह्माद्यानन्दसन्ततिः पराप्रत्यक्षरीरूपा पश्यन्ती परदेवता मध्यमा वैकरीरूपा भक्तमानसान्तिका कामेश्वर प्राणनारी कृतज्ञा कामपूजिता शृङ्गाररसम्पूर्णा जयाजालन्धरस्थिता भोज्ञानपीठनिलया पुञ्जमण्डलवासिनी रघोयागक्रमाराध्या रहस्तर्पणतर्पिता सत्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता शरङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निर्ममा निर्वाण सुखदायिनी नित्यषोडशिकारूपा श्रीकण्ठार्थशरीरिणी प्रभावति प्रभारूपा प्रसिद्धा परमेश्वरी मूला प्रकृतिर्व्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयनकुमुदाह्लादकौमुदी भट्टहार्दमोभेदभानुसन्ततिः शिवदूति शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया जोपराधिष्ठेष्टाधिष्ठपूजिता अप्रमेया सुप्रकाशा मनोवाचामगोचरा चिच्चित्तिश्चेतनारूपा जडजडात्मिका गायत्री व्याहृतिः सन्ध्याद्विजवृन्ननिषेविता तत्त्वासना भगवती तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सिंहमहिमानित्ययवनामदशालिनी मदघातरक्ताक्षी मधुर्वाडलगण्डभूः चन्दनद्रव्यदिग्धाङ्गी जाम्बैयुगुसुमप्रिया कुशला कोमलाकारा कुशला कोमलाकारा कुलकुलेश्वरी कुलकुण्डलया कौलमार्गदर्परसेविता कुमारगणनादाम्बा दुष्टिपुष्यरमतिर्धुतिः शान्तिस्वस्तिमतिर्कान्तिर्नन्दिनी विघ्ननाशिनी यशोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलया चरणिवासिनी सुमुखिर्नलनिःशुभ्रशोभना सुरनायिका कालकण्ठी कान्तिमदीक्षोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्थावर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनलया रक्तवर्णातृलोचना खट्वाङ्गाय प्रहरणावतनेकसमन्विता पायसान्नप्रिया त्वत्सा पशुलोकभयङ्करी अमृताय महाशक्तिसमृता डाकिनेश्वरी अनाहताक्षरया श्यामाभावदनद्वया हंसोज्ज्वलाक्षमालादीतराधरसंस्थिता कालरात्र्यादिशक्तौगावृतास्मितौदनप्रिया महावीरेन्द्रवरदा रागिण्यम्बा स्वरूपिणी मणिपुरात्यनुलयावतनत्रये संयुधा वज्राधिकायुपपेदाडामर्यादिभिरावृता रक्तवर्णामांसनिष्ठा गुणा न प्रेदमानसा समस्तभक्तसुखदा स्वरूपिणी समस्त स्वाधिष्ठानां सुखदादिरुक्तमनोहरा शूलाध्यायुधसम्पन्ना पीतवर्णाधिकर्वेदा मेधोनिष्ठामतप्रीता वल्जन्यादिसमन्विता सद्यान्नसर्गहृदयागागिनी मूलाधाराम्बुजारूढा पञ्चवक्त्रादिसंस्थिता अंकुशादिप्रहरणाव्रतादिनिषेविता उद्बोधनसर्गजिता दागिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनलया रक्तवर्णा शुक्लवर्णा मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्राणिकरसिकाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधाधरा शुक्ला संस्थिता सर्वतोमुखी सर्वोदनप्रीतिचित्तायागिन्यम्बा स्वरूपिणी स्वाहा स्वदामतिर्मेधा श्रुतस्मृतिरणत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना गुलामुजार्चिता बन्धमोचिनी बन्धुरालया विमर्शरूपिणी विद्यावेदाधिजगद्वधूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्याचिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलमृदमुखीडालिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्यामिडानी मित्ररूपिणी नित्यतृप्ता भक्तनिर्नियन्त्रे निखिलेश्वरी मैत्रादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानगणरूपिणी माध्वीपालसामत्ता मातृका वर्णरूपिणी महाकैलासनिलया मृणला मधुतर्लता। महानियादयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामकोटिका कटाक्षशङ्करी भूता कमला कौलिसेविता सरस्वता चन्द्रैवा बालस्थेन्द्रधनुप्रभा हृदयस्तार विप्रख्या त्रिकोणां दलदीपिका साक्षायिने दैत्यान्द्रे दक्ष यज्ञविनाशिने तरान्तरदीर्घाक्षेतरः सजलोन्मुखे गुरुमूर्तिर्गुरुणतिर्गोमाता गुहजन्मभुव देवेशी दण्डनीतिस्तादहराकाशरूपिणी प्रत्यपन्मुख्यराकान्तादिमण्डलपूजिता कलात्मिका कलानादा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटि ब्रह्माण्डाजननी दिव्यविग्रह क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुराद्विजवृन्दाद्याद्रमूर्तिरस्तहेश्वरी दक्षरी दिव्यगन्धाद्या सिन्दूरतिलकाञ्चिता उमाशैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रह वेदान्त संवेद्या सत्यानन्दस्वरूपिणी गोपामुद्रार्चिता लीला क्लुप्तब्रह्मादृश्यहिदारिज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छा शक्तिज्ञान शक्तिक्रिया शक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सतसद्रुपधारिणी अष्टमूर्तिरजाति त्रिलोकयात्रा विदायिनी एकाकिनी भूमरूपा निर्दयिता दैतवर्जिता अनदावसुतावृत्ता ब्रह्मात्मैकस्वरूपिणी बृहते ब्राह्मणे ब्राह्मे ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भाववर्जिता सुखाराध्या शुभकरी जोपना सुलभागतिः राजराजेश्वरी राजदायिनी राज्यवल्लभा राजद्गुर्वा राजपीडनिवेशननिजाश्रिता राजलक्ष्मीक्रोशनादा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसंसागरमेखला दीक्षिता दैत्यशमनी सर्वलोकवशिङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकालपरिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती सहस्रमयी वाम्बा गुह्यरूपिणी मुक्ता सदा शोधिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोतीर्णभगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी कनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायण प्रीतानन्दी विद्यानटेश्वरी विद्याजगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी रास्यप्रियालैकलीलज्जारम्भाधिवन्दिता भवदावसदा वृष्टिपापारण्यदवानला सौभाग्यदूलवातुलाजराध्वान्तरविप्रभा भाग्यादिचन्द्रिका भक्तचित्तकेकनाकना लोकपर्वतसंवाली मृत्युदारुकुटारिका माहेश्वरी महाकाली महाग्राजा महाशना पर्णाचिण्डिका चिण्डमण्डासुरनिषूदिनी क्षरात्मिका सर्वक्षरात्मिका सर्वलोकेशी विश्वधारिणी प्रवर्गदात्री शुभकात्र्यम्भका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धजपा पुष्पनिभाकृतिः ओजोवती धृतिधरा यज्ञरूपा प्रियव्रता सुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलयां दारुकुसुमप्रिया विराराध्या विराडूपा विरजा विश्वतोमुखी प्रत्यगोपा पराकाशा प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिण्यस्तराजदूः त्रिपुरेशी जयस्तेनानिस्त्रैगुण्यपरात्परा सत्याज्ञानन्दरूपसामरस्य परायणा कपर्धिनी कालमाला कामधुः कामरूपिणी कलानिधिः काव्यकालारसज्ञारससेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्दामा परमानुः परात्परा पाशास्ता पाशमन्त्री परमन्त्रविवेदिनी मूर्ता मूर्तानि च वृत्ता मणिमानसांसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सति ब्राह्मणे ब्रह्मजनने बहुरूपा बुधाक्षिता रसवित्रे प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्रे पञ्चाषट् वीररूपिणी नृशृङ्गला वक्तस्था वीरमाता वेत्रसूः मुकुन्दा मुक्तिमेव मूलाविग्रहरूपिणी भवज्ञा भवरोगग्ने भोजप्रवर्धिनी चन्द्रधारा शास्त्रधारा मन्त्रसारतलोदरी उदारकीर्तिरुत्तमा वैभवा वर्णरूपिणी जन्ममृत्युजरादृप्ता जनविश्रान्तिदायिनी सर्वोपनिषदुष्टुष्टा शान्तितीतकलात्मिका गम्भीरगणान्तस्था गर्विता कानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रह कार्या कारणनिर्मुक्ता कामकीर्तरङ्गिता कनकनकदातङ्कलीला विग्रहधारिणी अजाक्षेन्द्रमुक्ता मुक्ता क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गणलया दृष्टा त्रिगुणमालिनी निरामाया निरालम्बा स्वात्मा नामसुधा स्मृतिः संसारपङ्कनिर्मग्न समुद्धरण पंडिता यज्ञप्रिया यज्ञकर्तृ यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा द्रुमावा वैष्णवी विष्णुरूपिणी अयोनिर्योनिर्लया कोटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीरानिष्कम्या नादरूपिणी विज्ञाननकलना काल्या विदग्धा वैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदा युवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वा पद्विनिवारिणी स्वस्था स्वभावमुद्राधीराधीरसमर्चिता चैतन्यार्गतमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा निष्ठा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या धरस्मरमुखाम्बुजा कौलिनी केवला नर्ग्या कैवल्यपददायिनी। कैवल्यपददायिनि स्तोत्रप्रिया स्तुतिमती स्तुतसंस्तुतवैभव मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिनी प्रगल्भा परमोदारा परमोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चादिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसंख्यो अपचारिणी शाश्वती शाश्वतेश्वर्या शर्मदा शुभमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुककुसुमा प्रज्ञा बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेशाद्या सुवासिनी सुवासिन्यक्षिण प्रीता शोभना शुद्धमानसा सिद्धधर्मण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्डेशी त्रिगुणाम्बा त्रिकोणगा अनगाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासाभिषेकनाथा षडत्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानात्वन्तदीपिका आबालगोपविदिता सर्वानुल्यङ्गशासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका। एवं श्रीललितादेव्यानां రామదాసరకం జగుః. మిగిలినటువంటి కుంకుమని అమ్మవారి దగ్గర 3 సార్లుగా సమర్పించేసాడు. మహాకాళ్యై నమః, మహాలక్ష్మీ నమః, మహాసరస్వత్యై నమః. మా కుంకుమను అందరూ కూడా కొట్టు పెట్టుకుని దానం చేయండి. ఆ అర్చన చేసిన కుంకుమని ఇంటికి తీసుకెళ్ళవచ్చు. అమ్మవారి విగ్రహాలు Thank you. Video.